भूर्भुवः स्वः ॐ स्वादिष्ट दशयुगतस्य वैश्वामित्र मधुचन्द ऋषि सोमः पवमान देवता गायत्री छन्दः पवमान जगते महास्नानकर्मणे विनियोगः। ॐ स्वादिष्टया मदिष्टया पवस्व सोमधारया इन्द्राय वातव सुतः रक्षोहा विश्वदर्शनीरभियोनिमयो हतं धृणा सतस्तमा सतत वरीवो धातमो भवो महिष्ठ वृत्रहन्तमः परशिराधो मधोनाम् अभ्यर्ष महानाम् देवानां विधिबन्धस अभिवादमुदस्रवः त्वामच्छातरामसीदति दिवे दिवे इन्द्रत्वेन आससः पुनातीते परितुतं सोमं सूर्यस्य दुहिता वारेण सशतं तना तमे मण्विः समर्यया गृह्णन्ति यो षणदश सुसारः पाद्यो दिवि तमे हिन्वन्त्यग्रुवो धमन्ति वा क्रूरं धृतिं त्रिधातु वारणं मधु अभिस्ममग्न्यावतः गृह्णन्ति धीनवाशिषो सोममिन्द्राय वातवि पश्चादिन्द्रमदस्वा विश्वापुत्राणि जिघ्नते सुरमघा च महते। ॐ।